युद्धकाण्डः एकोनसप्ततितमः सर्गः नरान्तकवधः। एवं विलपमानस्य रावणस्य दुरात्मनः श्रुत्वा शोकाभितप्तस्य त्रिशिरावाक्यमब्रवीत्। एवमेव महावीर्यो हतो नस्तामध्यतमः। न तु सत्पुरुषा राजन् विलपन्ति यथा भवान्। नूनं त्रिभुवनस्यापि पर्याप्तस्त्वमसि प्रभो। स कस्मात् प्राकृत इव शोचस्यात्मानमीदृशम्। ब्रह्मदत्तास्ति ते शक्तिः कवचः सायकोधनुः। सहस्रखरसंयुक्तो रथो मेघस्वनो महान्। त्वया सकृद्विशस्त्रेण विशस्ता देवदानवाः। स सर्वायुधसम्पन्नो राघवं शास्तुमर्हसि। कामं तिष्ठ महाराज निर्गमिष्याम्यहं रणम्। उद्धरिष्यामि ते शत्रून् गरुडः पन्नगानिमा। शम्बरो देवराजेन नरको विष्णुना यथा तथाद्य शयितारामो मया युधि निपातितः। श्रुत्वा त्रिशिरसो वाक्यं रावणो राक्षसाधिपः। पुनर्जातमिवात्मानं मन्यते कालचोदितः। श्रुत्वा त्रिशिरसो वाक्यं देवान्तकनरान्तकौ। अतिकायस्य तेजस्वी बभूवुर्युद्धहर्षिताः। तातोऽहमहमित्येवं गर्जन्तो नैरदर्शभाः। रावणस्य सुतावीराः शक्रतुल्यपराक्रमाः। अन्तरिक्षगताः सर्वे मायाविशारदाः। सर्वे त्रिदशदर्पघ्नाः सर्वे च रणदुर्जयाः। सर्वे सुबलसम्पन्नाः सर्वे विस्तीर्णकीर्तयः। सर्वे समरमासाद्य न श्रूयन्ते पराजिताः। देवैरपि स गन्धर्वैः स किन्नरमहोरगैः। सर्वेऽस्त्रविदुषो वीराः सर्वे युद्धविशारदाः। सर्वे प्रबलविज्ञानाः सर्वे लब्धवरास्तथा। सतैः तथा भास्करतुल्यवर्चसैः सूतैर्वृतः शत्रुबलप्रमर्दनैः। रराजराजा मघवान्यथामरैः वृतो महादानवदर्पनाशनैः। सपुत्रान् सम्परिष्वज्य भूषयित्वा च भूषणैः। आशीर्भिश्च प्रशस्ताभिः प्रेषयामास संयुगे। युद्धोन्मत्तञ्च मत्तञ्च भ्रातरौ चापि रावणः। महापार्श्वं प्रमत्तञ्च भ्रातरञ्च महोदरम्। रक्षणार्थं कुमाराणां प्रेषयामास संयुगे। तेऽभिवाद्य महात्मानं रावणं रिपुरावणं। कृत्वा प्रदक्षिणञ्चैव महाकायाः प्रतस्तिरे। सर्वौषधीभिर्गन्धैश्च समालभ्य महाबलाः। निजग्मुर्नैरृतश्रेष्ठाः षडेते युद्धकाङ्क्षिणः। त्रिशिराश्चातिकायाश्च देवान्तकनरान्तकौ। महोदरमहापार्श्वौ निर्जग्मुः कालचोदिताः। ततः सुदर्शनं नागं नीलजीमूतसन्निभम्। ऐरावतकुले जातमारुरोह महोदरः। सर्वायुधसमायुक्तस्तूणीभिश्च स्वलङ्कृतः। रराजा गजमास्थाय सवितेवास्तमूर्धनि। हयोत्तमसमायुक्तं सर्वायुधसमाकुलम्। आरुरोहरतश्रेष्ठं त्रिशिरा रावणात्मजः। त्रिशिरारथमास्थाय विरराज धनुर्धरः। स विद्युतुल्कः शैलाग्रे सेन्द्रचाप इवाम्बुदः। त्रिभिः किरीटैः शुशुभे त्रिशिरास रथोत्तमे। हिमवानिव शैलेन्द्रः स्त्रिभिः काञ्चनपर्वतैः। अतिकायोऽपि तेजस्वी राक्षसेन्द्रसुतस्तदा। आरुरोहरतश्रेष्ठं श्रेष्ठः सर्वधनुष्मताम्। सुचक्राक्षं सुसंयुक्तं स्वनुकर्षं सकूबरं। तूणिबाणासनैर्दीप्तं प्रासासिपरिघाकुलं। स काञ्चनविचित्रेण मुकुटेन विराजता। भूषणैश्च बभौमेरुः किरणैरिव भास्वतः। स रराजरथे तस्मिन् राजसूनुर्महाबलः। पुरतो नैरृतशार्दूलैर्वज्रपाणिरिवामरैः। हयमुच्छ्वैश्रवःप्रख्यं श्वेतं कनकभूषणं। मनोजवं महाकायमारुरोहनरान्तकः। गृहीत्वा प्रासमुल्काभं विरराज नरान्तकः। शक्तिमादाय तेजस्वी गुहः शीखिगतो यथा। देवान्तकः समादाय परिघं वज्रभूषणं। परिगृह्य गिरिन्दोर्भ्यां वपुर्विष्णोरिवडम्बयन्। महापार्श्वमहाकायो गदामादाय वीर्यवान्। विरराज गदापाणिकुबेर इव संयुगे। प्रतस्थिरे महात्मानो बलैरप्रतिमैर्वृताः। सुरा इमा वारकावत्या बलैरप्रतिमैर्वृताः। तान् गजैश्च तुरङ्गैश्च रथाश्चाम्बुदनिस्वनैः। अनुजग्मुर्महात्मानो राक्षसाः प्रवरायुधाः। ते विरेजुर्महात्मानः कुमारा सूर्यवर्चसः। किरीटनः श्रियाजुष्टाग्रहा दीप्ता इवाम्बरे। प्रगृहीता बभूतेषां चत्राणामवलिस्थिता। शारदाभ्रप्रतीकाशा हंसावलिरिवाम्बरे। मरणं वापि निश्चित्य शत्रूणां वा पराजयम् इति कृत्वा मतिं वीरा निर्जग्मुः संयुगार्थिनः। जागर्जुश्च प्रणेदुश्च चिक्षिपुश्चापि सायकान्। जगृतुश्चापि ते वीरा निर्यान्तो युद्धदुर्मताः। क्वेलिता स्फोटितनिनदैश्च चाल च वसुन्धरा।
राक्षसां सिंहनादैश्च पुस्फोटेन तदाम्बरं तेऽभिनिष्क्रम्य मुदिता राक्षसेन्द्रा महाबलाः तादृशर्वानरानेकं समुद्यतशिलानगं हरयोऽपि महात्मानो दादृशैर्नैरितं बलम् हस्त्यश्वरथसम्बाधं किङ्किणीशतनादितं नीलजीमूतसङ्काशं समुद्यतमहायुधम् दीप्तानलविप्रख्रैः सर्वतो नैऋतैर्वृतं तद्दृष्ट्वा बलमायान्तं लब्धलक्षाः समुद्यतमहाशैलाः सम्प्रणेतुर्महाबलाः अमर्ष्यमाणा रक्षांसि प्रतिनर्दन्ति वानराः ततः समुत्कुष्ठरवं निशम्य रक्षोगणा वानरयूथपानाम् अमृष्यमाणाः प्रहर्षमुग्रं महाबला भीमतरं विनेदुः ते राक्षसबलं घोरं प्रविश्य हरियूथवाः वीचैरुरुद्यतैः शैलैर्नगाः शिखरिणो यथा केचिदाकाशमाविश्य केचिदुर्व्यां प्लवङ्गमाः रक्षसैन्येषु सङ्क्रुद्धाश्चरेरुर्धृतमशिलायुधाः द्रुमांश्च विपुलस्कन्धान् गृह्य वानरपुङ्गवाः तद्युद्धमभवत्घोरं रक्षो वानरसङ्कुलं ते पादपशिलाश्चैलैश्चक्रुर्वृष्टिमनोपमां बाणोघैर्वार्यमाणाश्च हरयो भीमविक्रमाः सिंहनादान् विनेदुश्च रणे वानरराक्षसाः शिलाभिश्चूर्णयामासुः यासुधानान् प्लवङ्गमाः निजगृहो संयुगे क्रुद्धा कवचाभरणावृतान् केचिद्रथगणान् वीरान् गजवाजिगतानपि निजगृहो सहसाप्लुत्य यासुधानान् प्लवङ्गमाः शैलशृङ्गाच्चितागांश्च मुष्टिभिर्वान्तलोचनाः चेलुः पेतुश्च नेदुश्च तत्र राक्षसपुङ्गवाः राक्षसाश्च शरैस्तीक्ष्णैर्बिबिदुः कपिकुञ्जरान् शूलमुत्कलखड्गैश्च जग्मुः प्रासैश्चरशक्तिभिः अन्योन्यं पातयामासुः परस्परजयेषिणः रिपुशोणितदिग्धाङ्गास्तत्र वानरराक्षसाः ततः शैलैश्च खड्गैश्च विसृष्टैर्हरिराक्षसैः मुहूर्तेनावृता भूमिरभवच्छोणिताप्लुता विकीर्णपर्वताकारैरक्षोभिरभिमर्दनैः आसीद्वसुमतीपूर्णा तदा युद्धमदान्वितैः आक्षिप्ताः क्षिप्यमाणाश्च भक्तशूलाश्च वानरैः पुनरङ्गैस्थिता चक्रुः आसन्ना युद्धमद्भुतं वानरान् वानरेणैव जघ्नुस्ते रजनीचराः राक्षसान् राक्षसैरेव जघ्नुस्ते वानरा अपि आक्षिप्य च शिलास्तेषां निजघ्नु राक्षसाहरीन् तेषां चाच्छिद्यशस्त्राणि जघ्नु रक्षांसि वानराः निजघ्नुः शैलशूलास्त्रैर्बिभिदुश्च परस्परं सिंहनादान् विनेदुश्च रणे वानरराक्षसाः छिन्नमवर्तनुत्राणा राक्षसा वानरैर्हताः रुधिरं प्रस्तुतास्तत्र रससारमिव द्रुमाः रथेन च रथं चापि वारणेनैव वारणं हयेन च हयङ्के चिन्निजघ्नुर्वानरारणे प्रहृष्टमनसः सर्वे प्रगृहीतमहाशिलाः हरयो राक्षसान् जग्मुः द्रुमैश्च बहुशालिभिः तद्युद्धमभवद्घोरं रक्षो वानरसङ्कुलं क्षोपैर्परैरर्धचन्द्रैश्च भल्लैश्च निशितैः शरैः राक्षसा वानरेन्द्राणां चिच्छिदुः पादपान् शिलाः विकीर्णैः पर्वताग्रैश्च द्रुमैश्चिन्नैश्च संयुगे हसैश्च कपिरक्षोभिर्दुर्गमा वसुधाभवत् ते वानरा गर्वितहृष्टचेष्टाः सङ्ग्राममासाद्य भयमिमुच्य युद्धन्तु सर्वे सह राक्षसैस्तैः नानायुधाश्चक्रुरदीनसत्त्वाः तस्मिन् प्रवृत्ते तुमुले विमर्दे प्रहृष्यमाणेषु वलीमुखेषु निपात्यमानेषु च राक्षसेषु महर्षयो देवगणाश्च नेदुः ततो हयं मारुततुल्यवेगम् आरुह्य शक्तिं निशीतां प्रगृह्य नरान्तको वानरराजसैन्यं महार्णवं मीनमिमाविवेश समादरान् सप्तशतानि वीरः प्रसाने दीप्तेन विनिर्बिर्भिभेद एकक्षेणेनेन्द्ररिपुर्महात्मा जघानसैन्यं हरिपुङ्गवानां तदृश्च महात्मानं हयपृष्ठे प्रतिष्ठितं चरन्तं वरसैन्येषु विद्याधरमहर्षयः स तस्य ददृशे मार्गो मांसशोणितकर्दमः पतितैः पर्वताकारैर्वानरैरभिसंवृतः यावद्विक्रमितुं बुद्धिं चक्रुः प्लवकपुङ्गवाः यावदेतानतिक्रम्य बिर्बिभेदपरान्तकः ज्वलन्तं प्रासमुद्यम्य सङ्ग्रामाग्रे नरान्तकः ददाह हरिसैन्यानि वनानीव विभावसुः यावदुत्पाटयामासुः वृक्षान् शैलान् वनौकतः तावत् प्रासहताः पेतुः वज्रकृत्ता इवाचलाः दिक्षु सर्वासु बलवान् विचचार नरान्तकः प्रामरद्नन् सर्वतो युद्धे प्रावृट्काले यथानिलः न चेकुर्धावितं वीरा न स्थातुं स्पन्दितं भयात् उत्पतन्तं संयान्तं सर्वान् विव्याध वीर्यवानेकेनान्तकल्पेन प्रासेनादित्यतेजसा
भिन्नानि हरिसैन्यानि निपेतुर्धरणीतले वज्रनिष्पेषसदृशं प्राशस्याभिनिपातनं न शेकुर्वानराः सोढुं ते विनेदुर्महास्वनं पततां हरिवीराणां रूपाणि प्रचकाशिरे वज्रभिन्नाग्रकूटानां शैलानां पततामिव ये तु पूर्वं महात्मानः कुम्भकर्णेन पातिताः ते स्वस्था वानरश्रेष्ठा सुग्रीवमुपतस्थिरे विप्रेक्षमाणः सुग्रीवो ददर्श हरिवाहिनीं नरान्तकभयत्रस्तां विद्रवन्तीमितस्ततः विद्रुतां माहिनीं दृष्ट्वा स ददर्श नरान्तकं गृहीतप्रासामायान्तं हयपृष्ठे प्रतिष्ठितम् अथोवाच महातेजा सुग्रीवो वानराधिपः कुमारमङ्गदं मीरं शक्रतुल्यपराक्रमं क्षोभयन्तं मरिबलं क्षिप्रं प्राणैर्वियोजय स भर्तुर्वचनं श्रुत्वा निष्पपाताङ्गतस्ततः अनीकान् मेघसङ्काशान् मेघानीकादिवांशुमान् शैलसङ्घातसङ्काशो हरीणामुत्तमोऽङ्गदः रराजाङ्गदसन्नद्धः सधातुरिव पर्वतः निरायुधो महातेजाः केवलं नखदंष्ट्रवान् नरान्तकमभिक्रम्य वालिपुत्रो ब्रवीत्वचः तिष्ठ किं प्राकृतैर्बिर्हरिभिस्त्वं करिष्यसि अस्मिन् वज्रसमस्पर्शं प्रासं क्षिप्रममोरसि अङ्गदस्य वच श्रुत्वा प्रचक्रोध नरान्तकः सन्दश्य दशनैरोष्ठं विनिश्वस्य भुजङ्गवत् अभिगम्याङ्गदं क्रुद्धो वालिपुत्रं नरान्तकः प्रासं समाविध्य तदाङ्गदाय समुज्ज्वलन्तं सहसोत्ससर्ज स वालिपुत्रो रसिवज्रकल्पे बभूव भग्नो न्यपतच्च भूमौ तं प्रासमालोक्य तदा विभग्नं सुपर्णकृत्तोरगभगोपकल्पं तलं समुद्यम्य स वालिपुत्रस्तुरङ्गमं तस्य जघानमूर्ध्नि निबघ्नतालुः स्फुटिताक्षितारो दिष्क्रान्तजह्वोचलसन्निकाशः न तस्य वाजी निपपात भूमौ तलप्रहारेण विशीर्णमूर्धा नरान्तकः क्रोधवशं जगाम हतं तुरङ्गं पतितं निरीक्ष्य स मुष्टिमुद्यम्य महाप्रभावो जघानशीर्षयुधिवालिपुत्रम् अथाङ्गदो मुष्टिविभिन्नमूर्धा शुश्रावतीव्रं रुधिरं भृशोष्टं मुहुर्विजज्वाल ममोह चापि संज्ञां समासाद्य विसिस्मये च अथाङ्गदो वज्रसमानवेगं संवर्त्य मुष्टिं गिरिशृङ्गकल्पं निपातयामास तदा महात्मा नरान्तकस्योरसि वालिपुत्रः स मुष्टिनिष्पिष्ठविभिन्नवक्षा ज्वालावमच्छोणितदिग्धगात्रः नरान्तको भूमितले पपात यथा चलो वज्रनिपातभग्नः अथान्तरिक्षे त्रिदशोत्तमानां मनोकसां चैव महाप्राणादः बभूव तस्मिन्निहते क्रियवीरे नरान्तके वालिसुतेन सङ्ख्ये अथाङ्गदो राममनःप्रहर्षणं सुदुष्करं तत्कृतवान् ह्यविक्रमं विसिस्मये सोऽप्यति वीर्यविक्रमः पुनश्च युद्धे स बभूव हर्षितः इत्यार्षे श्रीमद् रामायणे वाल्मीकिआदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां नरान्तकवधो नाम 59तमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।